अभिषेकपद्धति श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि पाहि नः पादुके यस्याः विदास्यन् अभिषेचनम् आभिषेचनिकं भाण्डं चक्रे रामप्रदक्षिणं राघवस्य चरणौ पदावनि प्रेक्षितुं त्वदभिषेकमीशतुः आभिषेचनिकभाण्डसन्निधौ यत्प्रदक्षिणगतिः शनैर्ययौ मूर्धाभिषिक्तैर्नियमेन वाह्यौ विचिन्त्य नूनं रघुनाथपादौ रत्नासनस्तां मणिपादुके त्वां रामानुजन्मा भरतोऽभ्यसिञ्चत् भ्रातुर्नियोगेऽप्यनिवर्तमानं राज्याभिषेकं च परित्यजन्तं रामानुजौ तौ ननु पारतन्त्र्यात् उभाभ्यां भवती जिगाय निवेश्य रङ्गेश्वरपादरक्षे भद्रासने सादरमभ्यसिञ्चत् वसिष्ठो मनुवंशजानां महीक्षितां वंशपुरोहितस्त्वां कृताभिषेका भवती यतावत् रङ्गेशपादावनिरत्नपीठे गङ्गानिपातस्नपितां सुमेरोः अदित्यकाभूमिमदश्वकार वसिष्ठमुख्यैर्विहिताभिषेका राज्यासने रामनिवेशयोग्ये तुष्टावरङ्गेश्वर पादरक्षे प्राचेतसस्त्वां प्रथमकवीनां रक्षोवदार्तं मणिपादरक्षे रामात्मनो रङ्गपतेः प्रवासे रक्षोपकाराद्भवती वितेने राजन्वतीं कोसलराजधानीं प्राप्ताभिषेकमणिपादरक्षे प्रतापमुग्रं प्रतिपद्यमानां शशासपृथ्वीं भवती यतावत् साकेतसिंहासन सार्वभौमी दशाननादीन् मणिपादरक्षे जिगीषतो दाशरथेर्वियोगात् जातोपतापा त्वयि सम्प्रयुक्तैः तीर्थोदकैरुच्छ्वसिता धरित्री अध्यासितम् अनुमुखैः क्रमशो नरेन्द्रैः आरोप्य देवी भवतीं तपनीयपीठं राज्याभिषेकमनगं मणिपादरक्षे रामोचितं तव वशं भरतो वितेने स्नेहेन देवि भवतीं विषयेऽभिषिञ्चन् द्विसप्तसङ्ख्यभुवनोदरदीपरेखां जातं रघोद्वहदिवाकरविप्रयोगात् अन्धं तमिश्रम् अहरद्भरतः प्रजानां हस्तापचेयपुरुषार्थफलप्रसूतेः मूलं पदावनिमुकुन्दमहीरुहस्त्वं छायाविशेषमधिसध्यदसौ प्रजानाम् आवर्जितैस्त्वयि शुभैरभिषेकतोयैः अह्नाय रामविरहात् परिखिन्नवृत्तेः आश्वासनाय भवति मणिपादरक्षे तीर्थाभिषेकमपदिश्य वसुन्धरायाः चक्रे तदा समुचितं शिशिरोपचारं मालिन्यमाश्रितवती मणिपादरक्षे पङ्केन केकयसुता कलहोत्थितेन शुद्धिं परामधिजगाम वसुन्धरेयं त्वत्तक्षणान् निपतितैरभिषेकतोयैः
आवर्जितं मुनिगणेन जगद्विभूत्यै तोयं पदावनि तदा त्वयि मन्त्रपूतं मूलावसेकसलिलं निगमद्रुमाणां शापोदकं च समभूत् क्षणदाचराणां विप्रोषिते रघुपतौ भवती यतार्हं मान्ये पदे स्थितिमति मनुवंशजानाम् आत्मन्यतर्वनिपुनैः प्रहितैः प्रजानाम् अश्रून्यपाश्यत् अभिषेकजलप्रवाहैः प्रायो विशोषितरसा पतिविप्रयोगात् पर्याकुलीकृतसमुद्रपयोदरागौः अम्बत्वदीयम् अभिषेकपयः पिबन्ति धेनुर्बभूव जगतां धनधान्यदोग्ध्री वृत्ते यतावत् अभिषेकविधौ बभासे पश्चात्तवाम्ब भरतेन धृतः किरीटः आकस्मिकस्वकुलविप्लवशान्तिहर्षात् प्राप्तस्त्विषामिव पतेर्मणिपादुके त्वां मनुवंशपुरोहितेन मन्त्रैः अभिमन्त्र्य त्वयि पादुके प्रयुक्तम् अभिषेकजलं क्षणेन राज्ञां शमयामास समुत्थितान् प्रतापान् पादपादुपहृता रघुद्वहात् आलवालमिव पीठमाश्रिताम् अभ्यषेचि भवती तपोदनैः पारिजातलतिकेव पादुके अलगुभिरभिषेकव्यापृतैरम्बुभिस्ते दिनकरकुलदैन्यं पादुके क्षालयिष्यन् सकलु कमलयोनेः सूनुरादत्तमन्त्रेषु अधिकनियमयोगां शक्तिमातर्वणेषु दिनकरकुलजानां देवी पृथ्वीपतीनां निरुपदिमधिकारं प्राप्नुवत्यां भवत्या अजनिषतसमस्ताः पादुके तावकीन स्नपनसलिलयोगान् निम्नगास्तुङ्गभद्राः तव विधिवदुपात्ते सार्वभौमाभिषेके भरतसमयविद्भिः पादुके मन्त्रिमुख्यैः त्वदवधि निजकर्मस्थायिनीनां प्रजानां प्रथमयुगविशेषाः प्रादुरासन् विचित्राः अवसितरिपुशब्दान् अन्वभूस्त्वं तदानीं रघुपतिपदरक्षे लब्धराज्याभिषेकं चलितभुजलतानां चामरग्राहिणीनां मणिवलयनिनादैर्मेदुरान् मन्त्रघोषान् समुचितमभिषेकं पादुके प्राप्नुवत्यां त्वयि विनिपतितानां देवि तीर्थोदकानां ध्वनिरनुगतमन्त्रः सीदतां कोसलानां शमयितुमलमासीत् सङ्कुलानार्तनादान् दिविषदनुविधेयं देवि राज्याभिषेकं भरत इव यदि त्वं पादुके नान्वमंस्ताः कथमिव रघुवीरः कल्पयेदल्पयत्नः त्रिचतुरशरपातैस्तादृशं देवकार्यं कतिचन पदपद्मस्पर्शसौख्यं त्यजन्ति व्रतमतुलमदास्त्वं वत्सरान् सावधाना रघुपतिपदरक्षे राक्षसैस्त्रासितानां रणरणकविमुक्तं येन राज्यं सुराणाम् अथर्वोऽभज्ञं ते विधिवदभिषेकं विदधतां वसिष्ठादीनाम् अप्युपचितचमत्कारबरया
त्वदास्तान्यारङ्गक्षितिरमणपादावनि तदा लगीयस्यो जाता रघुपरिषदाहो पुरुषिकाः अभिषेचयतु स रामः पदेन वा स्पृशतु पादुके भवतीम् अविशेषितमहिमा त्वं क्व वा विशेषः क्षमा समेतानाम् इति श्रीरङ्गनाथपादुकासहस्रे अभिषेकपद्धतिः सप्तमी।